भगिनी भवती प्रथमश्लोकं वदति वा? पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। गतसप्ताहे तत्र सन्धिविषये किञ्चित् पठनम् अभवत्। आम्, तत्र चर्चसन्धिः। परसवर्णसन्धिः अनन्तरं चर्त्वसन्धिः इति आम्, तत्र तत्र एवं कुर्मः। तत्र परसवर्णसन्धिविषये उदाहरणानि यानि सन्ति तद् पठामः। तो सामान्यतया तत्र यदि वयं पश्यामः उदाहरणं तत्र प्रथमे भवती पठतु, भवती एकं वाक्यं पठतु, अहं द्वितीयं वाक्यं पठामि। आम्। सः अधिकान् अङ्कान् प्राप्तवान्। तत्र अङ्कान् इति अस्ति। सो तत्र किं भवति? अङ्क इति तत्र अनुस्वारः अम् इति, परन्तु तत् परं सो पदमस्ति, पदस्य अन्तः एव सः अनुस्वारः अस्ति। सो तर्हि तत्र तेन किं भवति? अनुस्वारस्य अनन्तरं किम् अस्ति तदनुगुणं उदाहरणं वर्गे व्यञ्जनं भवति चेत् वर्गे व्यञ्जनानां पञ्चमम् अक्षरं तत्र भवति। सो तदर्थमेव तत्र अङ्क इति तत्र यदा लेखनसमये तथा लिखामः। उच्चारणे तद् स्वाभाविकतया भवति अङ्कान् इति। तत्र तु किमपि न आवश्यकं। तत्र केवलं कश्चित् जनाः तत्र इत्युक्ते उच्चारणे तस्य दोषः भवति इति अस्ति अनुस्वार इत्यादि विषयेषु तत्र दोषः भवति तावदेव, परन्तु लेखने तत्र मुख्य अंशः। अस्तु, तो तथैव द्वितीयं वत्से दुरभिमानं मुञ्च इत्युक्ते त्यजतु इति अर्थः। तत्रापि मुञ्च चवर्गः अस्ति, तदर्थमेव चवर्गस्य अन्तिमम् अक्षरं। तो एवं कुर्मः। इदानीं तत्र वाक्यानि न वदामः, परन्तु तत्र पदानि वदामः। अनन्तरं तत्र उदाहरणं मण्डनं, तत्र तु टकारः अस्ति, तदर्थमेव ठ ड ढ न तत्र आगच्छति। मण्डनम्। आनन्दः आनन्दः आनन्द न आगच्छति। दकारः त थ द ध न। अस्तु वा? कम्पः, तत्र पकारः अस्ति, पवर्गः, प फ ब भ म मकारः आगच्छति। अहं करोमि का आगच्छति, तत्कारणेन ङ आगच्छति। सो अत्र इदानीम् एतावत्पर्यन्तम् अङ्कान्, मुञ्च, मण्डनम्, आनन्दः, कम्पः, एतेषु पञ्चसु पदेषु अनुस्वारः पदस्य अन्तः एव आसीत् तत्र। तदर्थमेव सः विकारः। सः विकारः इत्युक्ते तत् परिवर्तनम् इति अर्थः। विकारः इत्युक्ते परिवर्तनम् इति। परन्तु अहं करोमि इत्यत्र पदद्वयम् अस्ति। अहम् इति एकं पदं, करोमि इति अपरं पदं। यदा वयं मेलयित्वा लिखामः अहं करोमि एवं भवति। तत्र अनुस्वारस्य स्थाने कवर्गस्य अन्तिमम् अक्षरम् अहं करोमि इति, अहं करोमि इति तत्र यदा वदामः तदपि तथैव आगच्छति। परन्तु अत्र विकल्पः अस्ति। विकल्पः इत्युक्ते एवमपि लेखितुं शक्नुमः, अथवा अहम् इति एकं पदं, करोमि इति अपरं पदं। तत्र किं भवति? ककारः व्यञ्जनमिति कृत्वा तत् पूर्वतन पदं तस्य अन्ते अस्ति, तदर्थमेव तत्र एवं अनुस्वारः भवति। अस्तु वा? अहं करोमि इति, अहं करोमि अथवा अहं करोमि। वक्रं चलति, अत्रापि तथैव वक्रं चलति अथवा वक्रं चलति, चवर्गः, तदर्थमेव चवर्गस्य अन्तिमम् अक्षरम्। सो अत्र एकरीत्या पदच्छेदः करणीयः। अहं करोमि इति पदच्छेदः। चक्रं वक्रं चलति इति पदच्छेदः। तण्डमरुम् इति अस्ति। तत्र तु तत् इति अस्ति तत्र
तद् तत्र किं भवति अत्र तु किञ्चित् भिन्नं तवर्गः अस्ति तत्र तत् तत् डमरुं तत्र अनन्तरं तत्र तन् डमरुम् इति तत्र तत्र तवर्गस्य अन्तिम अनुस्वारः तत्र तत्र अन्य बेसिकलि क्षम्यतां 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 तं तं डमरुः इति उकारान्तः शब्दः सो सः डमरुः तं डमरुम् इति अस्ति तम् इति अस्ति तत् तमेव सो द्वितीया विभक्ति एकवचने तत्र मम भ्रमः सो तं डमरुम् इति अस्ति सो तत्र तं डमरुम् इति भवति सो तर्हि तत्रापि तथैव तं डमरुम् अथवा तं डमरुम् इति सः धनं सम्पादयति सम्पादयति तत्रापि अत्र कश्चित् विशेषः अस्ति सम्पादयति इत्यत्र एकरीत्या क्रियापदम् इत्युक्ते तत्र एकमेव पदं भवति इति चिन्तयामः परन्तु अत्र उपसर्गः अस्ति यत्र उपसर्गः भवति तत्र एकरीत्या तद् उपसर्गः पार्थक्येन एकं पदम् इति चिन्तयामः तत्र सो अत्र पदद्वयं सम् इति उपसर्गः पादयति इति तत्र क्रियापदं तेन अत्र द्विधा अपि लेखनं शक्यं सम् इति लेखयित्वा परन्तु अन्यः अपि एकः नियमः अस्ति कः नियमः उपसर्गयुक्तक्रियापदम् अस्ति तर्हि तत्र उपसर्गत्वेन एव तत् क्रियापदं लेखनीयमिति यु केनाट् सपरेट् उपसर्गः वक्रं चलति तत्र वक्रम् इति एकं पदं चलति इति एकं पदं तत्र अत्र सम्पादयति इट् इस् लैक् ए 1.5 इति चिन्तयतु 1.5 इत्युक्ते तत्र अनुस्वार एतद् परसवर्णसन्धिविषये अनुस्वारविषये भिन्नं पदं सम् इति परन्तु तत्र एतद् भिन्नं पदमिति चिन्तयामः परन्तु यथा वक्रं चलति पदद्वयं पृथक् पृथक् लिखामः अत्र लेखितुं न शक्नुमः किमर्थम् इत्युक्ते उपसर्गः क्रियापदेन सह एव भवेत् तत्र परन्तु सम् इति अपि पदं भवति इति कृत्वा उपसर्गः अपि तेन अनुस्वारः अपि सम्यक् सम्पादयति अथवा सम्पादयति एतदपि सम्यक् अस्तु वा अनन्तरं अत्र दशमे संलापः इति अस्ति तत्र तु वर्गीयव्यञ्जनं नास्ति अवर्गीयव्यञ्जनं यारा यारा लाव इति तत्र परन्तु यकारः लकारः भवति चेत् तेन किं भवति तत्र संलापः संलापः इति लकारस्य एव तत्र एवं किं भवति तत्र किं वदामः तत्र आदेशः भवति तत्र आदेशः न आगमः भवति क्षम्यताम् आगमः सो आदेशः आगमः तत्र भेदः कः ते वदन्ति आदेशः शत्रुवत् आगमः मित्रवत् इति वदन्ति सो मित्रवत् इत्युक्ते यत् यदक्षरं पूर्वं तत्र अस्ति तदपि तिष्ठति नूतनम् अक्षरमपि तत्र भवति इति आगमः इति आदेशः इत्युक्ते पूर्वं यदक्षरमस्ति तद् गच्छति नूतनं यद् परिवर्तनमिति चिन्तयामः तत् अक्षरम् आगच्छति इति आदेशः मित्रवत् आगमः शत्रुवत् आदेशः इति वदन्ति तर्हि संलापः तत्र सम् इति अस्ति लापः इति अस्ति तत्र तु ला इति पुनः आगच्छति परन्तु तत्पूर्वं यः तत्र अनुस्वारः अस्ति संलापः किञ्चित् तत्र लकारेण सह तस्य सम्बन्धः वर्तते संलापः इति तत्र परन्तु तत्र अनुस्वारस्य चिह्नः भिन्नं भवति किञ्चित् भिन्नं भवति
तत्र तत्र तु ते वदन्ति तत्र लकारस्य तत्र संलापः इति तत्र किमनुक्ते तत्र अनुस्वारस्य तत्र ध्वनिः यत् शृणुमः यथा कवर्गस्य का ख गा घ ङ तथा न भवति चा चा जा झा ञ तथा न भवति टा ठा डा ढा न मा तथापि न भवति किञ्चित् भिन्नप्रकारेण भवति संलापः तदर्थमेव तत्र एवं भिन्नेन चिह्नेन तत्र योजयन्ति अस्तु वा संयमनं संयमः यकारः तत्र तदर्थमेव अत्र कश्चित् दोषः अस्ति इति चिन्तयामि यत्र लिखितवन्तः उदाहरणं रूल् इति अस्ति किल नियमः प्रथमनियमः अनुस्वारः तत्र तत्परं व्यञ्जनम् अस्ति शा शा साः तद्विहाय इति अस्ति तर्हि तत्र तेन तत् वर्गस्य पञ्चमम् अक्षरम् आगच्छति इति प्रायः followed by any consonant na followed by वर्गीय consonant इति वक्तव्यं तेन तत् सम्यक् भवति प्रायः अनन्तरम् अनुस्वारः तत्र अन्ते भवति चेत् विकल्पेन इति अनन्तरम् एक्साम्पल्स् अपि 5 6 7 8 9 इति अस्ति 5 तत्र कम्पः इति अस्ति तथा नास्ति केवलं 5 तत्र दोषः अत्र भवती पठति वा तत्र इन् द एक्साम्पल्स् चोरदर्शनात् कम्पः उत्पन्नः सो कम्पः इति तत्र विसर्गः नास्ति भिन्नं पदं नास्ति कम्पः इति एकमेव पदं सो तदर्थमेव दोषेण तद् लिखितवन्तः इति चिन्तयामि तत्र अस्तु वा दोषः कः कम् भगिनी तत्र पश्यतु पठतु भवती तद् चोरदर्शनात् तद् न नियमं पठतु भवती तद् न तद् अधः पठतु इन् द एक्साम्पल्स् 1 6 7 8 and 9 above parasavarna sandhi is optional किं भवती किम् उक्तवती in the examples 1 6 7 8 and 9 above parasavarna sandhi is optional 1 इति लिखितवन्तः वा तद् पुरातनपुस्तकं चिन्ता मास्तु सो प्रथमं तु प्रायः भवत्याः पुस्तके कानि उदाहरणानि सन्ति न जानामि अत्र तु 5 6 7 8 9 इति अस्ति पञ्चम उदाहरणं तथा नास्ति पञ्चम उदाहरणं चोरदर्शनात् कम्पः उत्पन्नः तत्र परसवर्णसन्धिः आप्शनल् नास्ति नित्यः तत्र actually one is in मम पुस्तके एकम् is there that सत्यं भवत्याः पुस्तके यदस्ति न पठामः अत्र तु किञ्चित् लेटर् एडिशन् अस्ति अत्र यदस्ति तत् परन्तु तत् पुस्तकं संस्कृतभारत्याः अन्तर्जाले नास्ति किं पुस्तकं नूतनपुस्तकं किं नास्ति किमर्थं नास्ति अस्ति वा इत्युक्ते DLP तत्र गन्तव्यं भवत्या अहं सूचितवान् किल किं नास्ति वा तत्र अहं 3 दिनानि इदानीमेव क्रेतुम् इष्टवती वा पूर्वं न क्रीतवती भवती न this book I bought 4-5 years back तद् भिन्नं भगिनी परन्तु भवती पूर्वमेव उक्तवान् किल and it was in there ओके पुनः भवती वदतु किं किं कृतवती इति कन्फ्यूषन् अस्ति मम one the rule न रूल् नास्ति भवती पुस्तकं प्राप्तवती वा इति प्रथमप्रश्नः
I have this 12 books from भगिनी 2017. पुनः 12 बुक् विषये मां वदतु। एतत् पुस्तकं भवती क्रीतवती वा? न। किमर्थम्? When I checked in the DLP site, it was not there. कदा? Out of stock. अला कदा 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 दृष्टवती? Like week ago. हाँ, प्रथमं तु तत्र वीक् एगो इति वदति। अहं तु मासद्वयात् पूर्वमेव उक्तवान् क्रीणातु इति। जानामि भवती भारतं गतवती इत्यादिकं। अस्तु, सः एकः अंशः। अस्तु, भवती गतसप्ताहे तत्र दृष्टवती, पुस्तकं नासीत् इति वा? अस्तु, गतसप्ताहे इति मन्ये। एकक्षणम् तत्र कुत्र एतद् बुक् पर्चेस्? प्रवेश एकक्षणं तिष्ठतु। किमर्थं तथा अस्ति? तत्र अस्तु, एकक्षणं। हाँ, भवत्यौ तत्र किं भगिनी, अहम् इदानीमेव प्रयत्नं कृतवान्। तत्र अस्ति किल, पुस्तकं प्राप्तुं शक्नुवन्ति इति। भवती किं प्राप्तुम् इष्टवती? शिक्षा किल? अस्तु, तर्हि इदानीं तत्र दर्शयामि। अत्र पश्यतु, एबल् टु तत्र प्राप्तुं शक्तवान् तत्र। सो प्रायः भवती अत्र एतद् कृतवती वा? तत्र एकक्षणम्, एतदेव आगच्छति। अस्तु, एकक्षणम्। SBUSA has the DLP link. तत्र एव अहं गतवती। एकक्षणं, तत्र DLP मध्ये नास्ति भगिनी, पुस्तकभण्डारे पुस्तकभण्डारे नास्ति भगिनी, नास्ति वा? अस्तु, तत्र एवं कुर्मः भगिनी। अत्र पश्यतु, तत्र एतत्तु तत्र यदि स्टडी गच्छति किल, डिस्टेन्स् लर्निङ्ग् किल, तत्र सो तत्र गच्छति चेत् एतद् आगच्छति। अनन्तरं अधः आल् द वे अधः, प्रायः भवती अपि जानाति, अत्र बुक् पर्चेस् इति अस्ति किल, अत्र सो बुक् पर्चेस् अस्ति। अनन्तरम् अत्र विवरणानि पूरयतु। I got a different page. Oh, okay. I didn't see this page. So you need to go to here, book purchase iti asti. The last but 3. Yeah, I know this. Atra gatva atra purayitva
अतः भिन्नानि so many options आम् कन्नड हिंदी I तेलुगु never किमपि saw that. अत्र शिक्षा इंग्लिश इति अस्ति पश्यतु आम् आम् एतद् अस्तु वा तत्र आगच्छति अनन्तरं यू हैव टू फिल द फॉर्म एंड अदर थिंग्स अस्तु वा धन्यवादः महोदय तर्हि भवती किं करोतु भवती क्रीणातु क्रीत्वा विजया भगिनीं वदतु विजया भगिनी अपि प्रायः पुस्तकं न प्राप्तवती स्यात् तस्यापि 12 पुस्तकानि सन्ति इति चिन्तयामि अस्तु तर्हि भवत्यो तत्र अभ्यासं कृतवत्यो महोदय तृतीय अभ्यासे it says that in the examples below parasavarna sandhi is optional sambandhah sanjayah tatra उपसर्ग अस्ति तत्कारणे optional न भवति न अहं किम् उक्तवान् न तत्र विजया भगिनी भवत्याः समीपे एतत् पुस्तकमस्ति वा नमस्ते महोदय पाठ किं भागं महोदय न प्रथमं तु भवती एतत् पुस्तकं क्रीतवती वा इति न महोदय इदानीं पूर्वमेव अस्ति तदेव अहं पठामि किमर्थम् इत्युक्ते तत्र कदाचित् भेदः अस्ति भेदः भवति तदर्थमेव पुस्तकं क्रीणाति चेत् सम्यक् अस्तु तर्हि इदानीं तु पेज् 58 मध्ये स्मः अभ्यासं कुर्वन्तः स्मः सो तत्र पुस्तकस्य 14 चतुर्दश पुटे भागं 4 तृतीयपुस्तकस्य परसवर्णसन्धिः सप्तमः अंशः तृतीयपाठे पाठे सप्तमः अंशः तत्र अभ्यासः अस्तु तर्हि तत्र भगिनी अहं किम् उक्तवान् तत्र भवन्तः तत्र पुनः एतत् पठामः एते आगतवन्तः सो तत्र एकं प्रथमं षष्ठम् अनन्तरं नवमं च पश्यन्तु अस्तु वा सो सन्धयः परसवर्णसन्धिः एतानि वाक्यानि पठन्तु इति अस्ति किल तत्र अस्तु वा तत्र 10 वाक्यानि सन्ति प्राप्तवत्यः वा भवत्यः सो राष्ट्रीय भगिनी प्रथमं वाक्यं किम् क्षम्यतां महोदय सः अधिकान् अङ्कान् प्राप्तवान् अस्तु पर्याप्तं सरोजा भगिनी षष्ठं वत्से दुरभिमानं भगिनी षष्ठम् उदाहरणं वाक्यम् अहं करोमि एतत् कार्यं विजया भगिनी नवमं सः धनं सम्पादयति अत्र उदाहरणत्रयम् अस्ति प्रथम उदाहरणे अङ्कान् इति अस्ति तत्र किमस्ति अङ्कः इति एकमेव पदं पदस्य अन्तः तत्र अनुस्वारः अस्ति अम् इति यदा पदस्य अन्तः भवति तद् अनन्तरं यद् अक्षरम् अस्ति वर्गीयव्यञ्जनं भवति तर्हि तस्य तत् वर्गीयव्यञ्जनस्य अन्तिमम् अक्षरं तत्र लिखामः उदाहरणं तत्र अम् इति अस्ति तत्र राष्ट्रीय भगिनी अनन्तरम् अक्षरं किम् ककारः तर्हि तेन किं भवति क ख ग घ ङ तद् अन्तिमम् अक्षरं तत्र आगच्छति अङ्कान् इति अहं किम् उक्तवान् एतद् लेखनसमये तथा कुर्मः उच्चारणसमये स्वाभाविकतया तथैव भवति तत्र तु चिन्ता न करणीया unless some of us probably for example me have certain difficulty pronouncing certain letters for example
तथा भवति चेत् तत्र किमपि न भवति। किमित्युक्ते अस्माकं तत्र किं वदामः, उच्चारणं तथा अस्ति। तन्निमित्तं उच्चारणनिमित्तं रिहाब् गन्तव्यं भवति इत्यादिकं तद् भिन्नं। परन्तु लेखनसमये एवं लिखामः, यदा उच्चारयामः सम्यक् भवति एव तत्र। अस्तु वा? तत्र तु अङ्कान् इति पदमस्ति, पदस्य अन्तः अस्ति, अनन्तरं तदनन्तरं वर्गीयव्यञ्जनमस्ति चेत् तस्य वर्गस्य अन्तिमम् अक्षरम् इति तत्र नियमः, सामान्यनियमः। अनन्तरं तत्र सरोजा भगिनी, भवत्याः वाक्यमस्ति अहं करोमि एतत् कार्यमिति। अत्र किमस्ति, पदस्य अन्ते नास्ति, एकरीत्या पदद्वयमस्ति। अहम् इति एकं पदं, करोमि इति एकं पदं। यदा वदामः तदा तु कदाचित् वयं अहं करोमि इति वदामः, अहं करोमि इत्यपि वदामः। तत्र कथं सः जनः वदति तदनुगुणं भवति। सः विना तत्र किं वदामः, तत्र स्थगनं न स्थगयति। अहम् इति उक्त्वा करोमि इति वदति, तर्हि अहं करोमि इत्येव स्वाभाविकतया आगच्छति। अहम् इति तत्र स्थगयति, करोमि इति अनन्तरम् आगच्छति। तत्र अहम् इति तत्र अनुस्वारः। तर्हि अत्र यदा लिखामः तेन अहं करोमि, तत्र अनुस्वारस्य अनन्तरं ककारः अस्ति, पुनः तत्र कवर्गस्य अन्तिमम् अक्षरम् आगच्छति। एतदपि शुद्धम्, अथवा अहम् इति एकं पदं तत्र तदनन्तरं तत्र मध्ये अन्तरा भवति, अनन्तरं करोमि इति तत्र भवति। परन्तु महोदय, अहङ्कारम् इति पदम् अस्ति चेत् अहं करोमि, न अहङ्कारः तस्सः भिन्नः, तद् एकमेव पदं। तत्र तु तद् भिन्नं, तत्र तु समस्तपदं तद्। सो तत्र अहङ्कारम् एव भवति। एकक्षणं, सन्धिविषये किं वदन्ति, सन्धिः तत्र विकल्पेन इति प्रथमः नियमः। सन्धिः विकल्पेन, सन्धिः नेम् आप्शनल् इति एव अस्ति। सन्धिः आप्शनल् एव सर्वदा। परन्तु समासे उपसर्ग सहित क्रियापदे च नित्यः इति तत्र भवति सामान्यतया। अस्तु वा? इत्युक्ते उदाहरणम् उप प्लस् एति इति अस्ति, तत्र तु उपैति इत्येव लेखनीयं। तत्र उप एति उपैति इत्येव लेखनीयं। तत्र उप एति इति न लेखनीयम्, उपैति इत्येव लेखनीयम्। अस्तु वा? सो सन्धिः विकल्पेन, परन्तु समस्तपदं भवति, तत्र तु नित्यः। अहङ्कारः इति समस्तपदं, तदर्थमेव तत्र नित्यः। तत्र अहङ्कारः तथा न लिखामः। अस्तु वा? परन्तु अहं करोति इत्यत्र तु पदद्वयं, तद् भिन्नं। अनन्तरं समस्तपदम् इत्युक्ते किं, तद् भवन्तः अवगच्छन्तु। समस्तपदम् इत्युक्ते किं? समस्तपदम् इत्युक्ते सुबन्तद्वयम् अस्ति। अत्र तु अहमिति सुबन्तं, करोमि इति तिङन्तं। समस्तपदं समासः सुबन्तेन तिङन्तेन च न भवति, सर्वदा सुबन्तद्वयेन एव भवति। अस्तु वा? सो तदर्थमेव अत्र अहं करोमि इति समस्तपदं नास्ति, पदद्वयमस्ति। तेन यदा लिखामः विकल्पेन लेखितुं शक्नुमः। अहम् इति एकं पदं, करोमि इति अपरं पदम्, अथवा यदि वयं सन्धियुक्तं तत् लेखनं भवति इति अस्ति, तर्हि अहं करोमि इति। अस्तु वा? तदभवत्। अनन्तरम् इदानीं विजया भगिनी भवती पठति, भवती उक्तवती किल, सः धनं सम्पादयति इति। अत्र किम् अस्ति, दिस् इस् वेर् ऐ टोल्ड् राश्नि भगिनी, इफ् यु टेक् अंकान् as 1, अहं करोमि as 2, why 1 2, just for the
टु एक्स्प्लेन् इट् तावदेव वदामि, अन्यत् किमपि नास्ति। सम्पादयति इस् 1.5 इति। किमर्थं 1.5? किमर्थम् इत्युक्ते प्रथमं तु तत्र अहं करोमि इति अस्ति किल, सो तत्र अत्र सम् इति यदस्ति उपसर्गः, उपसर्गः सामान्यतया भिन्नं पदं भवति। सो सम् इति अपि एकं पदं, पादयति इति क्रियापदं भिन्नं पदम् अस्ति तत्र। सो तेन पादयति इत्युक्ते किं? पादयति इत्युक्ते पद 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 पादयति, पद इति प्राप्तम् अर्थं वा? प्राप्नोति, प्राप्नोति, अग्रे गच्छति इति अर्थः। हा, तर्हि अत्र किमस्ति? सम्पादयति। यदि वयम् अनुस्वारं लिखामः सम्यक्, अथवा मकारं लिखामः सम्यक् तत्र। सो परन्तु वि केनाट् रैट् लैक् अहं करोमि सपरेट् लेखितुं न शक्नुमः, बिकास् वयं जानीमः उपसर्गयुक्तं क्रियापदम् उपसर्गत्वेन एव लेखनीयम्। यु केनाट् सपरेट् इट् औट्। उदाहरणं यथा अहम् उक्तवान् उप इति, अथवा उपविशति, उप स्पेस् विशति लेखितुं न शक्नुमः, उपविशति इति एव लेखनीयम्। तथैव सम्पादयति, सम् इति लिखित्वा पादयति इति लेखितुं न शक्नुमः। हाँ, तदर्थे 1.5 इति वदामि। किमर्थम्? अहं करोमि तत्र वी केन् सपरेट् इट् औट्, पदद्वयम् इति सन्धि। अत्र तु सन्धिः विकल्पेन, परन्तु वी कान् सपरेट् औट् तत्र द्वयम्। अवगच्छन्ति वा? अङ्कानि इति एकं तत्र चिन्तयन्तु। अहं करोमि इति तत्र द्वितीयं इति चिन्तयामः। एतद् मध्ये भवति, सम्पादयति वा? तर्हि तत्र तदेव परसवर्णसन्धि। अनन्तरं तत्र या ल तद् भवति संलापः, तदेव तत्र अनन्तरम् अस्ति किल संलापः इति, संलापः। सो तत्र किं भवति? लकारः तत्र आगच्छति, परन्तु लकारात् पूर्वं यः अनुस्वारः श्रूयते सः अनुस्वारः किञ्चित् भिन्नः अनुस्वारः। वयं पञ्च अनुस्वारस्वरान् जानीमः एकरीत्या, तत्र क ख ग घ ङ तत्र, अनन्तरं च छ ज झ ञ टा ठ डा ढ ण म तथा। परन्तु संलापः इति वदामः किञ्चित् भिन्नं। तथैव यकारः आगच्छति, तत्रापि किञ्चित् भिन्नं भवति इति। अस्तु वा? तदेव वयं पठितवन्तः इदानीम्। अनन्तरम् अनन्तरसन्धिः तत्र चर्त्वसन्धिः इति। महोदय, परस्वर्णसन्धिविषये एकः प्रश्नः। कदापि कुत्रापि उपसर्गः आगच्छति, तत्र एकपदमेव भविष्यति खलु? सम्पादयति तदा एव कुत्र यदा कदापि उपसर्गः आगच्छति सर्वदा एकपदमेव भविष्यति। सत्यं सत्यं सत्यं। परन्तु सम् वा मा अर्थं मा अपि लिखितुं शक्नोति, अनुस्वारमपि। परसवर्णसन्धिः विकल्पेन भवति, परन्तु उपैति इति अस्ति, तत्र तु आ प्लस् ए ऐ वृद्धिसन्धिः, तत्र तु विकल्पः नास्ति, अत्र तु तत्र नित्यः। अस्तु, एकमेव पदं तत् उदाहरणार्थम्। उपैति इति एकमेव, तत्र न अन्य उदाहरणानि? उप इति अपि एकमेव पदत्वेन भवति, सम्पाद्यते अपि एकपदत्वेन भवति, परन्तु सन्धिविषये वदामि। एकपदत्वेन लेखनं एकं, सन्धिसहितम् अथवा सन्धिरहितं लेखनम् अपरम्। अस्तु वा? सो उपैति इति उपविशति, उपैति and सम्पादयति लिखामः। सो तत्र त्रिषु अपि तत्र उपसर्गः क्रियापदेन सह एव भवेत्, स्पेस् मा भवेत्। अस्तु वा? तद् सः नियमः। द्वितीयनियमः भवति सन्धिः भवतु वा मा भवतु वा, उपैति तत्र वृद्धिसन्धिः, तत्र तु नित्यः, तत्र तु विकल्पः एव नास्ति।
सम्पादयति तत्र परसवर्णसन्धिः तत्र विकल्पः अवगतम् आम् परन्तु तत्र अङ्कः मुञ्च तत्रापि सन्धि अस्ति परन्तु एकपदमेव सन्देह तत्तु एकम तत्र तु नियमः भिन्नः अम् तत्र किमस्ति भगिनी पदमस्ति पदस्य अन्तः अस्ति सम्पादयति तत्र तु पदद्वयम् अस्ति मुण्डनं मुण्डनम् आनन्दः तत्र सर्वत्र किमस्ति सः अनुस्वारः एकं पदमस्ति पदस्य अन्तः अस्ति एकस्य एव पदस्य अन्तः अस्ति परन्तु सम्पादयति तद् भिन्नं तत्र तु इफ् फॉर एग्जांपल पादयति इति आसीत् तत्र तु किं भवति पादं तत्र अनुस्वारः इति चिन्तयामः परन्तु तथा नास्ति अत्र सम्पादयति सम् तत्र अस्ति अवगच्छति वा सरोज मुण्डनमपि मध्ये खलु अस्ति महोदय मुण्डनं मण्डन एकक्षणं मण्डनमिति यदस्ति मण्डनम् इति तद् एकमेव पदं तत् सम्पादयति तत्र पदद्वयम् ओ अस्तु इदानीम् किमर्थं सम् इति आरम्भे अस्ति तदर्थमेव अस्तु सम् इति उपसर्गः मण्डनं तत्र उपसर्गः नास्ति किल अवगच्छति वा मण्डनम् एकपदमेव परन्तु पदे सन्धिः अस्ति सत्यं तत्र तु नित्यः तत्र तु तदेव उक्तवान् अङ्कान् मुञ्च मण्डनम् आनन्दः कम्पः पञ्च उदाहरणानि तेषु उदाहरणेषु अनुस्वारः पदस्य अन्तः अस्ति एकमेव पदमस्ति तदर्थमेव तत्र सन्धिः नित्यः अनन्तरम् अनुस्वारस्य अनन्तरं यदक्षरमस्ति वर्गीयव्यञ्जनं तदनुगुणं तस्य अन्तिमम् अक्षरं तत्र आदेशरूपेण आगच्छति सो अम् इति अस्ति तत्र अङ्क आगच्छति मुञ्च अञ्च आगच्छति मण्डनं न आगच्छति आनन्द नकारः आगच्छति कम्पः मकारः आगच्छति सो इदानीं भवती किं करोतु कम्पः सम्पादयति पश्यतु कम्पः इति एकमेव पदं सम्पादयति पदद्वयं तत्र सम् इति उपसर्गः कम्पः इत्यत्र उपसर्गः नास्ति अवगच्छति आम् अस्तु सो तर्हि तत्र अत्र किं चिन्तनीयमस्ति प्रथमं तु एकं पदं वा पदद्वयं वा इति एकमेव पदमिति तत्र यदि पदद्वयं कदा भवति सामान्यतया पूर्वमपि पदद्वयमेव आसीत् इदानीं सन्धिसहितं लिखितवन्तः इति तत्र भवति उदाहरणम् अहं करोमि वक्रं चलति तण्डमुलुं तत्र सर्वत्र पदद्वयम् अस्ति अहं करोमि वक्रं चलति तं डमरुं तम् इति अस्ति तत् तं डमरुं डमरुः इति उकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्ति एकवचने डमरुं तं सः डमरुः तं डमरुम् इति भवति अस्तु वा सो तत्र किमस्ति त्रिषु अपि पदद्वयमस्ति कृत्वा पदस्य अन्ते अनुस्वारः अस्ति तदनन्तरं तत्र कवर्गस्य अक्षरं चवर्गस्य अक्षरं किमपि अस्ति तदनुगुणं यदा वयं पदद्वयमपि योजयामः सन्धिं तत्र साधयामः तर्हि तत्तत् अनुस्वारस्थाने तत्तत् पञ्चमम् अक्षरम् आगच्छति अस्तु वा तदर्थमेव अहं करोमि वक्रं चलति तण्डमरुं तथा लेखितुं शक्नुमः अथवा अहं करोमि इति लेखितुं शक्नुमः अथवा वक्रं चलति इति लेखितुं शक्नुमः तं डमरुम् इति लेखितुं शक्नुमः अवगच्छति वा आम् सो पुनः सरोजा भगिनी अंकान मुंच मंडनम आनंदः कंपः देयर इज नो एक्सेप्शन तथैव लेखनीयम् अवगच्छति वा तदेकमेव पदं तत्र
आम्, आम्, अहं करोमि वक्रं चलति तण्डमरुं तत्र पदद्वयम् अस्ति तत्र विकल्पः अस्ति कः विकल्पः अहं करोमि इति मि- अथवा वक्रं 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 चलति इति चलति तं तं डमरुम् इति अस्तु वा तत्र यदि सन्धिं करोति तत्र तत्तत् वर्गे व्यञ्जनस्य अन्तिमम् अक्षरं तत्र आदेशरूपेण आगच्छति तदेव अस्ति इदानीं नवमम् उदाहरणं पश्यामः तत्र किमस्ति नवमं दशमं च तत्र सम्पादयति संलापः इति अस्ति एकमेव पदं तथैव लेखनीयं वि केनाट् रैट् लैक् अहं करोमि वक्रं चलति वक्रं चलति तथा स्पेस् युक्तं लेखितुं न शक्नुमः सम्पादयति लेखितुं न शक्नुमः सम्पादयति इत्येव लेखनीयं परन्तु लेखने विकल्पः कः विकल्पः तत्र सम् इति एकं पदमस्ति तदर्थमेव परसवर्णसन्धिः तत्र सम् अनुस्वारयुक्तम् अथवा सम्पादयति मकारयुक्तं वा भवितुम् अर्हति अवगच्छति वा आम्, हाँ सो तदर्थमेव उक्तवान् 1.5 इति सो अङ्कान् इति 1 भवति अहं करोमि इति 2 भवति both options are available but in सम्पादयति only some option is available not all अस्तु वा so you cannot separate it out तथैव संलापः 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 इति so यदा लिखामः वयं either we can say संलापः अथवा संलापः इत्यपि लेखितुं शक्नुमः आम् अस्तु भगिनि पुस्तके तु लिखितवान् इन् द एक्साम्पल्स् 5 6 7 8 न 9 न तत्र दोषः अस्ति वा तत्र दोषः एव तत्र 5 नास्ति 5 5 तु नास्ति 5 नास्ति एव 6 7 8 9 10 इति लेखनीयं प्रायः अस्तु 10 अपि नास्ति महोदय सल्लापः मैण्डेटरी खलु नित्यः खलु सल्लापः तद् संलापः लेखितुं शक्यते वा संलापः प्रायः विकल्पः इति चिन्तयामि अहं वदामि अस्तु वा श्रुत्वा वदामि अस्तु इदानीं चत्वसन्धिविषये पठामः तर्हि विजया भगिनी भवती पठति वा चत्वसन्धिः षष्ठः अंशः प्रथम उदाहरणं रामायणम् अनुष्टुप् छन्दसा रचितम् अस्ति अस्मत्पत्रं भवता प्राप्तं ननु दाक्षिण्य भगिनी एतादृक् कर्म किमर्थं कृतं सत्कीर्ति सम्पादनीया सर्वैः अस्तु सरोजा भगिनी मात्रा षट् खाद्यानि कृतानि अद्य विपत्कालं कोऽपि न इच्छति परिष्कारार्थं मया कृतं परिषत् कार्यं परिषत् कार्यं मया कृतम् एतादृशेषु तत्र किमस्ति अन्ते तत्र वर्गीयव्यञ्जनम् अस्ति तत्र किमपि वर्गीयव्यञ्जनं तदनन्तरं तत्र कर्कशव्यञ्जनम् इति वदामः कर्कशव्यञ्जनम् इत्युक्ते सामान्यतया वर्गीयव्यञ्जनेषु प्रथमं द्वितीयं च कर्कशम् इति वदामः तृतीयं चतुर्थं च मृदुव्यञ्जनम् इति वदामः अस्तु वा तर्हि तत्र किमपि वर्गीयव्यञ्जनं परन्तु अन्तिमम् अक्षरं विहाय तत्र यमगणानां तत्र वर्णाः अथवा अक्षराणि यानि सन्ति तानि विहाय तदस्ति उदाहरणम् अनुष्टुप् इति अस्ति बकारः छन्दः इति अस्ति सो छन्दः इति तत्र कर्कशव्यञ्जनं तेन किं भवति तो चवर्गस्य तत्र चवर्गः तत्र कर्कशव्यञ्जनमस्ति तदर्थमेव तत्पूर्वं किं भवति
मृदुव्यञ्जनं यदस्ति बकारः तस्यैव वर्गस्य कर्कशव्यञ्जनम् आगच्छति। उदाहरणं बकारः अल्पप्राणः कर्कश क्षम्यतां मृदुव्यञ्जनं तद् स्थाने पवर्गः पवर्गस्य प्रथमम् अक्षरं प किमर्थं ब अपि अल्पप्राणः पकारः अपि अल्पप्राणः सो पकारः मृदुव्यञ्जनं पकारः कर्कशव्यञ्जनं तद् तत्र आदेशः भवति तेन अनुष्टुप् अनुष्टुप् छन्दः इति अस्तु वा तथैव अस्मत् अस्मद् दकारः प इति अस्ति सो दकारस्य स्थाने तकारः अस्मत् इति भवति एतादृक् गकारः अस्ति एतादृक् इति भवति अनन्तरं सद् इति अस्ति दकारः सत् सत्कीर्तिः षड् दकारः खाद्यानि षट् खाद्यानि विपद् दकारः विपत् कालः परिषत् कार्यम् अस्तु वा तदेव अत्र अस्ति तर्हि एतद् सुलभमस्ति भवन्तः गृहे अभ्यासं कुर्वन्तु अस्तु वा परिषत् कार्यम् इत्युक्ते परिषत् कार्यं परिषत् कार्यम् इत्युक्ते परिषत् इत्युक्ते काचित् सभा अथवा काचित् संस्था भवेत् तत् कार्यमिति परिषत् कार्यम् अस्तु वा तत्र भारतदेशे तत्र राज्येषु विधानपरिषत् इति वदन्ति विधानसभा विधानपरिषत् इति वदन्ति सो तदेव इत्युक्ते तत्र 2 हौसेस् भवति किल स्टेट् लेवल् मध्ये अपि लोवर् हौस् भवति असेम्ब्लि विधानसभा इति वदन्ति कौन्सिल् इति भवति तत्तु लेजिस्लेटिव् कौन्सिल् विधानपरिषत् इति तत्र नाम अस्तु सो तत् कुर्वन्तु लौकिकन्यायः पङ्गुन्यायः अन्धः कश्चित् अस्ति पङ्गुः अपरः अस्ति अन्धः द्रष्टुं न शक्नोति पङ्गुः चलितुं न शक्नोति तर्हि परस्परसहयोगेन तत्र अन्धः किं करोति पङ्गुः वदति अस्तु भवान् आगच्छतु मम स्कन्धे उपविशतु किमर्थम् अन्धः तु चलितुं शक्नोति परन्तु द्रष्टुं न शक्नोति तर्हि पङ्गुः एवं तस्य नेत्रं भवति अनन्तरम् अन्धः पङ्गोः कृते पादः इव भवति तर्हि यत्र गन्तव्यं तत्र तौ अपि गच्छतः प्रायः एकः ऐस् क्रीम् पार्लर् गन्तुम् इच्छेत् ऐस् क्रीम् शाप् आपणं तत्र गच्छति अपरः चलनचित्रं द्रष्टुम् इच्छेत् तत्र इत्युक्ते कन्दः अस्ति सः द्रष्टुं न शक्नोति पङ्गुः द्रष्टुं इच्छेत् तथा किमपि सो तदेव इत्युक्ते परस्परसहयोगेन यदा उदाहरणं कश्चित् जनः सम्यक् गायति अपरः नृत्यति उदाहरणं तर्हि सः नृत्यं करोति एषः गायति तथा तेन तत्र रील् भवितुम् अर्हति इन्स्टाग्राम् मध्ये सो तदेव अन्धपङ्गु न्यायः इति अनन्तरं वृद्धकुमारी वाक्यन्यायः वृद्धकुमारी वाक्यन्यायः इति सो तत्र प्रथमं तु वृद्धकुमारी इति अस्ति इत्युक्ते काचित् महिला तस्याः विवाहः न जातः परन्तु वयः जातं तेन सा अधुना वृद्धा अस्ति परन्तु अविवाहिता कन्या अस्ति तर्हि कदाचित् तस्याः तपसा वा अन्यथा वा देवेन्द्रः सः सन्तुष्टः अभवत् पृच्छति वरं पृच्छतु किम् आवश्यकं तो सा तु बहु चतुरा अस्ति सा वृद्धकुमारी कन्या सा किं वदति विवाहः न जातः पूर्वं विवाहं कर्तुम् इच्छति न केवलं विवाहं कर्तुम् इच्छति
कन्या भूत्वा विवाहं कर्तुम् इच्छति। सो तदर्थमेव तत्र इदानीं तु वृद्धा जाता, विवाहः भवति चेत् प्रायः अपत्यानि न भवेयुः, तदर्थम् अपत्यानि अपि आवश्यकानि, अनन्तरं धनमपि अपेक्षितं, विवाहः अपि भवेत्। सो तत्सर्वम् एकत्रीकृत्य एकं वाक्यं सा पृच्छति। किमिति पृच्छति? मम अपत्यानि पुत्राः वा पुत्र्यः वा यत्किमपि ते सम्यक् रीत्या तत्र घृतम् इत्यादिकं संयुक्तं किमपि मधुरं तदपि सुवर्ण स्थालिकया खादेयुः इति। तो तर्हि अपत्यानि भवन्तु इत्युक्ते सा पुनः कन्या एव भवेत् किल, इत्युक्ते वयः न्यूनं भवेत्। अनन्तरं तत्र पुत्राः इति तत्र द्वयमपि भवति। प्रथमं तु वयः न्यूनं भवेत्, पुत्रः अपि भवन्ति। अनन्तरं ते पुत्राः तान् पुत्रान् एषा कथं पालयितुम् इच्छति, पोषयितुम् इच्छति, सुवर्ण स्थालिकया घृतमिश्रितं तद् तथा एवं किमपि यदा कदापि वयं तत्र चातुर्येण बहूनि अथवा बहून् अंशान् साधयामः एकस्मिन् समये, तदा वृद्धकुमारी वाक्यन्यायः इति वदामः। अस्तु वा? इत्युक्ते किमपि वदामः तेन तत्र अर्थाः भिन्नाः भवेयुः, एकः अर्थः एव न भवेत् तत्र। तथा उदाहरणं इदानीं अहं पृच्छामि भवन्तः तत्र गृहपाठं किमपि करोमि, सो अग्रिमसमये भवन्तः सर्वे परीक्षा भवति चेत् एतावत्पर्यन्तं यत् अहं पाठितवान् तत्र भवन्तः 100 अङ्कान् प्राप्नुवन्ति किल इति इत्युक्ते तन्निमित्तं भवत्यः किञ्चित् पठेयुः सम्यक् इत्यादिकं तथा। सो द्वित्राः अर्थाः यत्र भवन्ति तदा वृद्धकुमारी न्याय। सो तर्हि सङ्ग्राह्य विषयः इति अस्ति। महोदय तत्र वृद्धकुमारी न्याय विषये एकसमये अनेक कार्याणि प्राप्तवन्ति। अत्र तु किं लिखितवन्तः, वाक्यम् इति अस्ति किल, वाक्यं नाम वचनम् इति भवति। सो यदा किमपि वदामः तस्मिन् वाक्ये भिन्नाः अर्थाः यदा भवन्ति तदा वृद्धकुमारी वाक्यन्यायः इति वाक्यन्यायः। अस्तु अस्तु, एकवाक्ये बहवः भिन्नानि अर्थाः भवन्ति तथा। अस्तु, धन्यवादः। तर्हि सङ्ग्राह्य विषयाः भवतीषु का जानाति? ब्रह्मा मुरारी, कोऽपि जानाति वा? कापि जानाति एतं श्लोकं? भवती जानाति वा? अस्ति भगिनि? अस्तु, वदतु भवती, वयं शृणुमः। ब्रह्म मुरारी त्रिपुरान्तकश्च भानुः शशिभूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। तर्हि पदच्छेदं कुर्मः। अस्तु वा? ब्रह्मा, अत्र तु नकारान्तः पुल्लिङ्गशब्दः ब्रह्मन्, ब्रह्मा इति प्रथमाविभक्ति एकवचने भवति। इतोपि नपुंसकलिङ्गे अपि सः शब्दः अस्ति, नकारान्तः नपुंसकलिङ्गः ब्रह्मन् शब्दः। तद् ब्रह्म इति वदामः किल, तद् ब्रह्म ब्रह्मणि ब्रह्माणि इति भवति। अत्र ब्रह्मा ब्रह्माणौ ब्रह्माणः इति भवति। अस्तु वा? सो तर्हि ब्रह्मा मुरारिः, मुर इति कश्चित् राक्षसः, तस्य हरिः कृष्णः इति मुरारिः। त्रिपुरान्तकश्च, त्रिपुरान्तकः तु शिवः। सो ब्रह्मा मुरारिः त्रिपुरान्तकश्च भानुः, भानुः इत्युक्ते सूर्यः, शशि इत्युक्ते चन्द्रः,
भूमिसुतः इत्युक्ते मङ्गलग्रहः, बुधश्च, भूमिसुतः बुधः, बुधश्च, अनन्तरं गुरुः, शुक्रः, शनिराहुकेतवः। तत्र भानुः, शशिः, भूमिसुतः, बुधः, गुरुः, शुक्रः, अनन्तरं शनिराहुकेतवः, अन्ये त्रयः, आहत्य 9 ग्रहाः। तत्र कुर्वन्तु सर्वे मम सुप्रभातम्, एते सर्वे मम सुप्रभातं कुर्वन्तु इति प्रभाते वयं वदामः, अस्तु वा? यदा वयम् उत्तिष्ठामः प्रतिदिनम् एतमपि श्लोकं वदामः। सामान्यतः वयं कराग्रे वसते लक्ष्मीः श्लोकं वदामः, तथैव समुद्रवसने देवी तं श्लोकमपि प्रायः वदामः, तथा एतदपि वदामः। यदा उत्थानम् इत्युक्ते जागरितः भवामः तत्क्षणमेव कराग्रे वसते लक्ष्मीः, यदा शय्यातः उत्तिष्ठामः तत्र सः श्लोकः समुद्रवसने देवी, अनन्तरम् उत्तिष्ठामः ब्रह्मा मुरारिस् त्रिपुरान्तकारी। प्रति श्लोकम् इट् टेक्स् ओन्ली अबौट् 15 seconds किमपि। सो सामान्यतया त्रिपुरान्तकारी इति एव अहं त्रिपुरान्तकः अन्तकः इति अस्ति। तत्र त्रिपुरान्तकश्च इति लेखितं। त्रिपुरान्तकः च यूजुवली इट् इस् त्रिपुरान्तकारी इति अस्ति किल, ब्रह्मा मुरारी त्रिपुरान्तकारी इति एव अहं अत्र किं भवति, त्रिपुरान्तकः इत्युक्ते तत्र पुरत्रयम् आसीत् किल, तत्र पुरत्रयस्य अन्तकः, तस्य अन्त्यं संहारकः इति अर्थः, इत्युक्ते ध्वंसकः इति तत्र। What I was saying is, usually when you hear this in the radio or somewhere, they say Tripurantakari. न तद् सम्यक्, त्रिपुरान्तकः एव। तत्र मुरारी इति अस्ति किल, तेन ते डु इट्, तथा नास्ति। मुरारिः तत्र भिन्नः, मुरा प्लस् हरिः। अत्र त्रिपुरान्तकारी इत्युक्ते पुराणाम् अन्तं यः कृतवान् तस्य हरिः इति भवति। तद् अन्यः कोऽपि भवेत्, न तु शिवः। अवगच्छन्ति किल यत् वदामि? अन्तकः इति अस्ति, संहारं कृतवान् इति, तस्य हरिः इत्युक्ते शत्रुः इति भवति। अनन्तरं गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु इति स्नानसमये वदामः। अत्र पाठान्तरः एवं भवितुमर्हति, गङ्गे च यमुने कृष्णे अपि भवितुमर्हति, कृष्णानदीमपि योजयितुं शक्नुमः। गङ्गे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले अस्मिन् जले सन्निधिं कुरु। अत्र तु सम्बोधन भवति, हे गंगे, हे यमुने, हे कृष्णे, हे गोदावरी, हे सरस्वती, हे नर्मदे, हे सिंधु कावेरी च भवत्यः अत्र आगच्छन्तु, अस्मिन् जले भवतीनां सन्निधिः भवतु इति। अनन्तरं तत्र पूर्वं तु सांस्कृतिकभारतम् इति, अद्यत्वे अन्ये देशाः अन्ये देशाः इति वयं वदामः, परन्तु पूर्वं तु समग्रम् अखण्डं भारतम् इति वदामः किल, तत्र एतानि स्थानानि अपि आसन्, अथवा एतेषु स्थानेषु अपि भारतस्य संस्कृतेः प्रभावः नितराम् आसीत् इति। सो अद्यत्वे तत्र पाकिस्तानम् इति वदामः, बाङ्ग्लादेशः, नेपालं, टिबेट् इति स्थानं, श्रीलङ्का इत्यादि स्थानानि। अस्तु वा? तर्हि अत्र तृतीयपाठः समाप्तः। कृपया तृतीयपाठे ये प्रश्नाः सन्ति तद् कृपया लिखन्तु, प्रश्नाः सन्ति चेत् पृच्छन्तु। कोऽपि प्रश्नः अस्ति भवताम्?
मम प्रश्नः अस्ति लौकिकन्यायाः विषये अपि सङ्ग्रहविषया अपि सुभाषितविषया अपि कथं प्रश्नाः भवन्ति इति विषयान् प्रायः लेखितुं तत्र अन्धपङ्गुन्यायः इति तत्र लिखित्वा तस्य विश्लेषणं कुर्वन्तु इति वदेयुः। ओ एवं वा? सामान्यतया यतः अहम् उक्तवान्, अन्धः अस्ति, पङ्गुः अस्ति। अन्धः द्रष्टुं न शक्नोति, पङ्गुः चलितुं न शक्नोति, परन्तु परस्परसहयोगेन यत्र यत् कार्यं करणीयमस्ति द्वौ अपि मिलित्वा कुरुतः। येन इत्युक्ते कुत्रचित् समस्या अस्ति, परन्तु परिहारः अन्यत्र स्यात्। एकस्य समस्या एकः जनः तस्य समस्या अपरः जनः परिहरेत्, अपरस्य जनस्य समस्या एषः परिहर्तुं शक्नुयात्। परस्परसहयोगेन यदा समस्या निवारणं भवति तदा अन्धपङ्गुन्यायः तस्य प्रयोगः भवितुम् अर्हति, अथवा तस्य अन्धपङ्गुन्यायः इति यदस्ति तस्य अर्थः एवम् इति। आम् आम्। अस्तु, तर्हि मङ्गलशकुमुक्तं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। रोशनी भगिनी भवती, विजया भगिनी भवती च जाह्नवी शिबिरं गच्छतः। इदानीं समये एतदेव चिन्तनमस्ति। अस्तु, कृपया रोशनी भगिनी भवती अपि सकुटुम्बं गच्छतु। आम्। तत्रैव अस्ति, न्यूजर्सी मध्ये एव अस्ति। सरोजा भगिनी भवती तु तत्र आगच्छति किल अस्माकं नर्मदा शिबिरं। सो समानकाले भवति। जाह्नवी शिबिरं न्यूजर्सी मध्ये, सदर्न कैलिफोर्निया, आनाहैम कैलिफोर्निया, यत्र डिस्नी तत्र अस्ति, पार्क अस्ति, तत्र समीपे, डिस्नी मध्ये न भवति, समीपस्थे कस्मिंश्चित् देवालय एव कुत्रचित् गायत्री परिवार स्थानं, तत्र नर्मदा शिबिरमिति भवति। सो सरोजा भगिनी भवती ईस्ट कोस्ट मध्ये कोऽपि अस्ति तं जनं वदतु, भवन्तः जाह्नवीं गच्छन्तु इति। किं दिनाङ्के महोदय? नर्मदा समानसमयः, जाह्नवी नर्मदा समानसमयः, लेबर् डे वीकेण्ड्। नूतनशिबिरम् अस्मिन् वर्षे वा? सत्यं, पूर्वमपि एकवारम् अभवत् 2008 मध्ये, बहु पूर्वं। तस्य अनुवर्तनम् इदानीं। सो आगस्ट् 31 शनिवासरः ततः आरभ्य भवति, परन्तु शुक्रवासरे रात्रौ आगच्छन्तु इति अस्ति। नर्मदायां प्रायः शनिवासरे प्रभाते एव आगच्छन्तु इति स्यात्, न जानामि, परन्तु तत्र जाह्नव्यां तु शुक्रवासरे रात्रौ आगमनं शक्यम्। आदिनं शनिवासरः, आदिनं भानुवासरः, अर्धदिनं सोमवासरः। अत्र चिन्तयामि प्रायः शुक्रवासरे आगन्तव्यम् इति अस्ति अत्रापि नर्मदायां। सो नर्मदायां तु प्रायः सायङ्काले शुक्रवासरे, आदिनं शनिवासरः, प्रायः 3/4 दिनं भानुवासरे इति अस्ति, इत्युक्ते सोमवासरे नास्ति नर्मदायां। सो भवत्यौ नर्मदा विषये वदन्तु मित्राणि, कोऽपि सदर्न कैलिफोर्निया मध्ये अस्ति गच्छन्तु इति। तथैव सरोजा भगिनी जाह्नवी विषये तत्र ये तस्याः मित्राणि सन्ति तानि वदति। अस्तु वा? मिलामः महोदय। प्रायः फ्लैयर् मध्ये अपि लिखितुं भवितुम् अर्हति किल, एतत् वेस्ट् कोस्ट् मध्ये अपि चलति इति। तत्र भवती किं करोतु, यदा भवतीनां मेलनं भवति किल तदा सूचयतु। maybe they can put one line इत्युक्ते people in California at the same time किं तादृशं। तथैव सरोजा भगिनी अपि नर्मदा शिबिरस्य मेलने वक्तुं शक्नोति। फ्लैयर् मुख्यतया नर्मदा विषये वदति, परन्तु अन्तः समानसमये ईस्ट कोस्ट एतत् शिबिरं भवति इति अपि सूचयन्तु। अस्तु वा? तथैव जुलै मासे, जुलै 19, 20, 21 च 19, 20, 21 जुलै, one month from now, सियाटल् समीपे वितस्ता इति शिबिरं। सो तदपि वितस्ता इति
वितस्ता इति तत्र तत्र नदी वा महोदय? नदी वेदे अस्ति। तत्र पञ्जाब् राज्ये पञ्चनद्यः सन्ति किल, तासु सेटलेज् वा किमपि तस्य नाम पूर्वं वितस्ता इति आसीत्, वेदे अस्ति। अस्तु, मिलामः। शुभरात्रिः। शुभरात्रिः, शुभदिनं। सर्वे भवन्तु सुखिनः। न उक्तवन्तः, उक्त्वा गच्छामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। शुभम। धन्यवादः। धन्यवादः।